बलिमथनविहारात् वर्धमानस्य विष्णोः अखिलमतिपदद्भिर्विक्रमैरप्रमेयः अवधिमनधिगच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तटभुवि यमुनायास्तुषीयन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत् पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखा शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्ताम् उन्नतिं प्राप्नुवन्ती मधुरिपुपदरक्षे यद्वशे नैव तेषाम् अनितरसुलभं तद्धमहस्तापचेयम् जकृदपि भुवनेऽस्मिन्शार्ङ्गिणः पदुके त्वाम् उपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणाम् शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदन्ते पादुके रक्ष्यमासीत् अनुदयनिधनानामागमानां निधानं परिचितपदपद्मां दुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देविमन्दरमाल्यं निगमपरिमळैस्ते वासयन्तीव का देवाः कनकसरिदनुपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां या फलानां सवित्री बाहसि निगमवृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मा पद्मवासानिषेव्ये पादकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्चूडापीडे निपीडयितुं क्षमे दुरितसरितामोघानेता नमोघविसर्पिणः क्रमपरिणमद्वेद्धश्रेणीशिखा मणिघट्टना मसृणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जनरक्षणक्षपणसङ्गिनोरङ्गिणः पवित्रतममाद्र्ये भगवतः पदत्रद्वयम् शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनम् प्रधाव्यचरणम् निजम् प्रणिदधाति यत्र प्रभुः यदध्वरभुजां शिरःपदयुगञ्चरङ्गेशितुः दृढं घटयितुं क्षमं भवति शेषशेषित्वतः शिरस्त्रमिदमस्तु मे दुरितसिन्धुमुष्टिं धयं कदध्वविहति क्षमं किमपि समुत्क्षिपति चेतसि स्थिरनिवेशिता तवकी मुकुन्दमणिपादुके वासना उदर्कपरिकर्कशान् उपरि पर्वणा खर्वितान् अनर्थशतगर्भितान् अमरशं भयी बिभ्रमान् मिगाहं ते रङ्गक्षितिपतिपदत्रायिणि सकृद्वहं तस्त्वामन्तर्विनिहितकूचे लव्यतिकराः मदोद्दामस्तम्बे रमकरटनिर्यन्मधुझरी तरीबाहप् ेङ् खद्भ्रमरमुखरामङ्गणभुवम् अधिदैवतमापतत्सुकल्पेष्वधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणाकाचन पादुकामयीनः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गळा वा अनपायपदाधिरोहिणी वा मम रङ्गेशविहारपादुके त्वं श्रुतिसीमन्तपदप्रसाधनार्हाम् अधिरङ्गमुपा स्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदपि क्षमसेन किं परेषाम् त्रिदशादीश्वरशेखरे निवेशं द्वितयं प्रतियन्तिरङ्गभर्तुः कतिचित् काञ्चनपादुके शरण्यम् अभयान्वितमग्रिमं करं वा पदां भुजं वा भरताश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपदादभिन्नभूमा